Namaste devotees. Today Shatavisha Nakshatra has come. This nakshatra is governed by Rahu Graha Deva, and by listening to this mantra today Rahu doshas will be mitigated. Other benefits include removal of negative energies and all types of worldly fears. This mantra is named as Sri Narasimha Kavacha mantra and is told by Lord Brahma himself. Listen to this mantra today with faith and devotion for 108 times each today in the morning and evening. Also comment as Om Shri Narasimhaya Namaha. त्रैलोक्यं क्षोभयत्येवं त्रैलोक्य विजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये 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 त्रैलोक्यं क्षोभयत्येवं त्रैलोक्य विजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये
त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत्
भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये
त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत्
भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये
त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये त्रैलोक्यं क्षोभयत्येवं त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचश्च राक्षसादानवश्च ये